Chapter 1, Sloka 27. Shvashuran suhrudaschaiva, Shvashuran suhrudaschaiva, Shvashuran suhrudaschaiva, Senayorubhayorapi, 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 Shvashuran suhrudaschaiva, Senayorubhayorapi, श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् शमीक्ष्य स कौन्तेयः तान् समीक्ष्य स कौन्तेयः तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् सर्वान् बन्धूनवस्थितान् तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् तां समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान्. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.